हरिओं श्री गुरुभ्यो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वेलकम टू सेशन 27 ऑफ विष्णु सहस्रनामं लर्निंग। इन दिस सेशन फर्स्ट वी विल रिव्यू व्हाट वी हैव लर्नड इन द प्रीवियस सेशन, सो प्लीज सिंग अलोंग विथ मी। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः। Excellent work. Now let's get started with session 27. In this session, first I will say 1 to 2 words. Please repeat after me. विहाय सगतिर्ज्योतिः सुरुचिर्हुत भुग् विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुत भुग् भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षी लोकादिष्ठान मद्भुतः सनात सनातनतमः कपिलः कपीरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति
स्वस्तिभुक् स्वस्तिदक्षिणः आरौद्रः कुंडली चक्री विक्रमयोर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमीणां वरः विद्वत्तमो वीतभयः पुण्यश्रवण कीर्तनः Excellent work. Let's do that one more time. One to two words. First I will say, please repeat after me. Vihay sagatir jyotihi suruchir huta bhug vibhuhu रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग् भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षी लोकादिष्ठान मद्भुतः सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्तिदक्षिणः आरौद्रः कुंडली चक्री विक्रमयोर्जितशासनः शब्दातिगः शब्दसहः शिशिरः
शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः। क्षमीणां वरः विद्वत्तमो वीतभयः। पुण्यश्रवण कीर्तनः। Great job. Now let's try to do one sentence at a time. First I will say, please repeat after me. विहाय सगतिर्ज्योतिः सुरुचिर्हुत भुग् विभुः। रविर्विरोचनः सूर्यः सवितारविलोचनः। अनन्तो हुत भुग् भोक्ता सुखदो नैकजोग्रजः। अनिर्विण्णः सदामर्षी लोकादिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्तिदक्षिणः। आरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमीणां वरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। Excellent work. Now let's recite all the shlokas together. Please sing along with me. विहाय सगतिर्ज्योतिः सुरुचिर्हुत भुग् विभुः।
रविर्विरोचनः सूर्यः सवितारविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षी लोकादिष्ठानमद्भुतः। सनाथ सनातनतमः कपिलः कपीरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। Excellent work. With this, we will conclude session 27 of Vishnu Sahasranamam learning. Let's meet again in session 28. Shri Gurubhyo Namaha. Sarvam Shri Krishna Arpanamastu.